चन्द्राहिरण्मयीं लक्ष्मीं जातवेदो भावः जातवेदो लक्ष्मी मनपगामिनी यस्यां हिरण्यविन्देय गामस्वपुरुषाणः अश्वपूर्वां प्रजवद्या हस्तिनाथप्रवरे श्रियं देवी ममवये श्रीमां देवी मठदां तां स्वस्तितां हिरण्यप्राकारां ज्वलन्ते देवतां तर्पयन्ते परमे शिवां पद्मवर्णां तामिहो पवये श्रियां चन्द्रप्रभासा यशसा ज्वलन्ते श्रियं लोके देवदुष्टावदानां तां पद्मनीं शरणं प्रपद्ये अनाक्षीर्मेण नश्यां त्वां गृहे आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तवृक्षो अनिर्वः तस्य तपसानुरक्तो भज गोविन्दं मूढमते प्राप्ते साङ्गी वेदमरणे नैलक्षति लोकजनरणे अग्रेवाणे दृष्टे भानो रात्रो चेत् समर्पितजानो करतलभिक्षा तरुतलवासस्तदपि नमोच याशापाश भज गो